वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। अहं प्रणम्या भट्ट सोमनाथ संस्कृतविश्वविद्यालयद्वारा आयोजितायाः संस्कृतकथाकथनस्पर्धायाः कृते कथां प्रस्तौमि। अहं गोवर्धनोद्धारकथां वदामि, सर्वे कृपया शृण्वन्तु। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अस्माकं प्रियः श्रीकृष्णः बाल्ये वृन्दावने खलु आसीत्। तत्र एकदा नन्दगोपः वृन्दावनवासिनश्च इन्द्रयागस्य सिद्धतां कुर्वन्ति स्म। तस्मिन् समये बालः श्रीकृष्णः इन्द्रपूजायाः किं फलं, कश्च उद्देशः इति अपृच्छत्। इन्द्रः प्रसन्नः भवति चेत् सः काले वृष्टिं कारयति, समृद्धिश्च भवति इति पिता नन्दगोपः अवदत्। तदा कृष्णः गोपालकानाम् अस्माकं गोवर्धनपर्वतस्य आराधनं समुचितं कर्म इति प्रतिपादितवान्। सर्वे कृष्णस्य वचनानुसारं गोवर्धनगिरिं समपूजयन्। एतत् इन्द्रः सहते किं? स्वस्य अवगणनात् क्रुद्धः इन्द्रः नन्दगोकुलं पीडयितुं सांवर्तकनामकान् मेघान् आज्ञापयत्। आकाशे विद्युत्स्फुरति स्म, मेघाः गर्जन्ति स्म, अतिशयवर्षधारया जलप्लवेन च भूमिरावृता अभवत्। अतिवर्षातिवाताभ्यां त्रस्ताः कम्पमानाः गोपाः गोप्यः पशवश्च हे कृष्ण कृष्ण रक्ष रक्ष इति गोविन्दं शरणं गताः। तदा परमकारुणिकः परमात्मा श्रीकृष्णः लीलया गोवर्धनगिरिम् एकेन हस्तेन उद्धृत्य छत्राकमिव धृतवान्। गोवर्धनस्य आश्रये सर्वे ग्रामजनाः पशवश्च रक्षिताः। एवं सप्ताहः अतीतः।